శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాం ఉపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణస్పతాన శృण्वन्नोतिभिस्सेदसाधनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रयवतु. गणेशाय नमः. सरस्वत्यै नमः. श्रीगुरुभ्यो नमः. हरि ओम. ओम जातवेदसे सुनभामसो ममराति यतो नितः दिवेतः तनः परिषतति दुर्गानि विश्वानावेव सिन्धुं दुरितात्यग्ने तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले तु दुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये. सुतरसितरसे नमः. अग्ने त्वं पारयानभ्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा. ऊश्च पृथिवी बहुलान उर्वी भवातोका यतनया यशय्योः विश्वाणिनो दुर्गः जातवेदः सिन्धुन्ननावा दुरिताधिवर्षिः. अग्ने अत्रैवन्मनसा गृणाणोऽस्माकं बोध्यविदाधनूनां रतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्तदस्तात्. तनः परिषदति दुर्गानि विश्वास्यामध्येवो अतिदुरितात्भिग्निः. रत्नासिकमीभ्यो त्वरेषु धनाच्चहोधानप्यच्चसस्ये स्वाञ्छाग्नेर्धनवं विप्रयस्वास्मभ्यं च सौभगमायजस्व. गोभिर्जुष्टमहिजो निषिग्धं तवेन्द्रविष्णोरनुसञ्चरेम. नाकस्य पृष्ठमपि सम्बसानो वैष्णवीं लोक इह मादयन्ताम्. कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्. मेधा देवी जुषमाणा न आघात् द्विष्वाची भद्रा सुमनस्यमाना त्वया दुष्टानुदमाना दुरुक्तान् बृहत्वधेम विदते सुवीराः. दुष्टऋषिर्भवति देवि त्वया ब्रह्मा गतश्रेरुतत्वया. त्वया दुष्टश्चित्रं विन्धते वशुसानूषत्व द्रविणो न मेधे. मेधाम इन्द्रो दधातु मेधां देवी सरस्वती. मेधां मे अश्विना भुभावा दत्तां पुष्करस्त्रजाम्. अप्सरासु चया मेधा गन्धर्वेषु चयन्मनः. दैवी मेधा सरस्वती आमां मेधासुरभिर्जुषताधु स्वाहा. आमां मेधासुरभिर्विश्वरूप हिरण्यवर्णां जगतीधिगम्याम् ऊर्जस्वती वयसा विन्वमाना. सामां मेधा सुप्रतीकाजुषन्ताम्. महि मेधां महि प्रजां मयि अग्निस्तेजो ददातु. महि मेधां मयि प्रजा महीन्द्र इन्द्रियं ददातु. महि मेधां मयि प्रजां महि सूर्यो भ्राजो ददातु. हंस हंसाहि विद्महे परमहंसाहि धीमहि तन्नो हंस प्रचोदयात्. न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः. हरेण नाकं निहितं गुहायां बिभ्राजते दध्यतयो विशन्ति.
वेदान्तविज्ञानसुनिश्चितार्थात् सन्न्यासयोगाध्यतयः शुद्धसत्त्वाः हे ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्त सर्वे नखरं विभावं परमेश्वभूतम् यत्पुण्डरीकम् पुरमध्यसग्रस्तम् तत्राविदघ्रम् गगनम् विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः अस्य प्रकृतिलीनस्य यः परः स महेश्वरः हर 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 ओम नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः अंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः जम्बवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूर्याय च नमः पार्याय च भार्याय च नमः प्रसरणाय चोत्तरणाय च नमः आधार्याय च राभ्याय च नमः दश्म्याय च भेन्याय च नमः सिगध्याय च प्रभाख्याय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ सञ्च मे मयश्च मे प्रियं च मे अनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे श्रेमश्च मे धृतिश्च मे पुष्पं च मे महश्च मे संभिश्च मे गात्रं च मे सूश्च मे प्रसूश्च मे श्रीरं च मे लयश्च मरुतं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे जीवादुश्च मे दीर्घायुध्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे शोषा च मे सुदिनं च मे ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः अंबिकतनया गजानन अंबिकतनया गजानन अंबिकतनया गजानन अंबिकतनया गजानन गजवदना गणनाथ गजानन गजवदना गणनाथ गजानन पाहि गणेश विनायक पाहि गणेश विनायक अंबिकतनया गजानन अंबिकतनया गजानन त्रिभुवन पालक मंगलदायक भुवन पालक मंगलदायक त्रिभुवन पालक मंगलदायक विद्या बुद्धि सिद्धि प्रदायक विद्या बुद्धि सिद्धि प्रदायक पाहि गणेश विनायक पाहि गणेश विनायक
జయ మా జయ మా ప్రేమమయీ సాయి మా జ్ఞానమయీ సాయి మా శివ శంభో శంభో శివ శంభో
Jai Jai Ram. Om Shri Ram Jai Ram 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 Jai Jai Ram. Sitaram Sitaram Sitaram. Sitaram Sitaram Sitaram. Radhe Shyam Radhe Shyam Radhe Shyam. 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 Om Shri Ram Jai Ram Jai Jai Ram. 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 Sitaram Sitaram Sitaram. Sitaram Sitaram Sitaram. Radhe Shyam Radhe Shyam Radhe Shyam. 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 Om Shri Ram Jai Ram Jai Jai Ram. Shivaya Namah Shiva Shivaya Namah Shiva Shivaya Namah Namah Shivaya. Shivaya Namah Shiva Shivaya Namah Shiva Shivaya Namo Namah Shivaya. Shivaya Namah Shiva Shivaya Namah Shiva Shivaya Namo Namah Shivaya. Shivaya Namah Shiva Shivaya Namah Shiva Shivaya Namo Namah Shivaya. Shivaya Namah Shiva Shivaya Namah Shiva. Shivaya Namah Shiva Shivaya Namah Shiva. Shivaya Namo Namah Shivaya. Shivaya Namo Namah Shivaya. Shivaya Namah Shiva Shivaya Namah Shiva Shivaya Namo Namah Shivaya. Shivaya Namah Shiva Shivaya Namah Shiva. Shivaya Namo Namah Shivaya. Shivaya Namo Namah Shivaya. Shivaya Namah Shiva Shivaya Namah Shiva Shivaya Namo Namah Shivaya. Bhavani